सम्यक् प्राणानायम्य ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः गोविन्दाय नमः हस्तौ प्रक्षाल्य ॐ प्रणवस्य परब्रह्म ऋषिः परमात्मा देवता दैवी गायत्री छन्दः प्राणायामे योगः ॐ नमो भगवते वासुदेवाय आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरोम् अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सवायुर्यन्दरश्रुतिः ॐ पृथिवीति मन्त्रस्य मेरुपृष्ठऋषिः सुतलं छन्दः कूर्मो देवता आसने विनियोगः विद्यालोका देवी त्वं विष्णुना धृता त्वं च धारयमान् देवी पवित्रं कुरु चासनम् अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्ते नश्यन्तु शिवाज्ञया अपक्रामन्तु भूतानि पिशाचाः सर्वतो दिशं सर्वेषामविरोधेन पूजा कर्म समारभे घंटस्थकरुणाय नमः सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नः शङ्खः प्रचोदयात् शङ्खधिष्ठात्रदेवताभ्यो नमः सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि संकल्पः गणानां त्वा गणपतिर्गो हवामहे प्रियाणां त्वा प्रियपतिर्गो हवामहे निधीनां त्वा निधिपतिर्गो हवामहे सोममहमजानि प्रथमा त्वमजासि प्रथम अम्बे अम्बिकें बालिके नमानयति कश्चन शास्त्रश्वाकाः सुभद्रिकान् गणेशाम्बिकाभ्यां नमः ध्यानार्थे आवाहनार्थे गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि संकल्पः ॐ श्री विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य श्रीब्रह्मणोऽह्नि द्वितीयपरार्धे श्रीश्वेतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथमचरणे जम्बूद्वीपे भूरलोके भरतखण्डे भारतवर्षे आर्यावर्तैकदेशान्तर्गते हिमालयदेशे बद्रिकारण्ये केदारखण्डे बाल्यकिल्याश्रमे मायापुरीमण्डले दक्षप्रजापतिक्षेत्रे भागीरथ्याः पश्चिमदिग्भागे श्रीसूर्यगिरि आश्रमे गङ्गातटे विक्रमशके बौद्धावतारे रौद्रनाम्नि संवत्सरे श्रीमार्तण्ड श्रीसूर्ये उत्तरायणे ग्रीष्म ऋतौ महामाङ्गल्यप्रदमासानां मासोत्तमे मासे वैशाखमासे गङ्गासप्तम्यां महाशुभपुण्यतिथौ शुक्लपक्षे वर्णमणिजकरणे गुरुवासरे कर्कराशिस्थिते श्रीचन्द्रे वृषभराशिस्थिते श्रीसूर्ये देवगुरौ शेषेषु ग्रहेषु यथा यथा राशिस्थिताराशिषु तत्सु एवं गुणगुणविशेषेण विशिष्टायां शुभपुण्यतिथौ अच्युतगोत्रोत्पन्नः स्वामीवर्याः मम श्रुतिस्मृतिपुराणोक्ता पुण्यफलप्राप्त्यर्थम् आयुर्वारोग्यैश्वर्य अभिवृद्ध्यर्थम् आश्रमस्य निजकल्याणार्थम् श्रीगङ्गापूजन अहं कारयिष्ये। गणपतिं ध्यायेत मा गणानां त्वा गणपतिर्गो हवामहे प्रियाणां त्वा प्रिय
नित्यपतिको हवामहे निधिरान्पानिधिपतिको हवामहे असो मम अहमजानि गर्भधमात्मजासि गर्भधम्मा अम्बे अम्बिके बालिके नमानयति कश्चन शास्त्रश्वाकः सूर्यकां लीलवासिनीं ज्ञानार्थे आवाहनार्थे गन्धाक्षपुष्पाणि समर्पयामि नमस्करोमि। गंगा जी का दान करेंगे। ओम श्रीश्चाते लक्ष्मीश्चापत्न्या महोरात्रे पार्श्वे नक्षत्राग्नि रूपमश्विनोऽप्यात्तं विष्णन्निपाणामं इकाणा सर्वलोकं इकाणा। गंगादेव्यै नमः। ध्यानार्थे आसनार्थे सर्वोपचारार्थे गन्धाक्षपुष्पाणि समर्पयामि नमस्करोमि। पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि शान्तेनात्मनीयञ्जलं समर्पयामि सर्वाङ्गे शुष्णानीयञ्जलं समर्पयामि। पयस्नानं पायाः पृथिव्यां पाय ओकाधि भूपायो दिव्यन्तरिक्षे पायोधाः पायस्वतीः प्रदिशाः गंगादेव्यै नमः। पयस्नानं समर्पयामि। पयस्नानान्ते शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आत्मनीयञ्जलं समर्पयामि। दधिस्नानं दधिक्रामणो आकारिकं विष्णो रसवसीयप्पाजिनः सुराभिनो मुखाकारप्राण आयोगुहितारिकता। गंगादेव्यै नमः। दधिस्नानं समर्पयामि। दधिस्नानान्ते शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आत्मनीयञ्जलं समर्पयामि। घृतस्नानं घृतं मिमिक्षे घृतं सियाजो निर्घृते श्रीतो घृतं सियाधाम अनुभवाधामा वाहमादाय समसवाः घृतं स्वेकापक्षीप्रियम्। घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आत्मनीयञ्जलं समर्पयामि। मधुस्नानं मधुपाता अरितायते मधुक्षरन्ति सिन्धवः मध्वीर्नः सन्तोषधीः मधुरक्तमुतो कासो मधुमत्पार्थिवग्नो राजः मधुदियोरस्तुनः प्रीता मधुमान्नोपनस्पतिं मधुमान् अस्तु सूर्यः मध्वीर्गावो भवन्तु नः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानान्ते आत्मनीयञ्जलं समर्पयामि। शर्करास्नानम् अपाग्गोरसमुदवाय सग्गो सूर्ये सन्तग्गो समाहितं अपाग्गोरसस्याजो रसस्तम्भो गृह्णाम्युत्तममुपयाम गृहीतो शीघ्रायित्वा दुष्टं गृह्णाम्ये तेजो निरिन्द्रायित्वा दुष्टातमम्। शर्करास्नानं समर्पयामि। शर्करास्नानान्ते शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आत्मनीयञ्जलं समर्पयामि। पञ्चामृतस्नानं ॐ पञ्चानद्याः सरस्वतीमपीयन्ति ससरोदसः सरस्वती तु पञ्चधाशो द्विषे भवत्सरिता। गंगादेव्यै नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आत्मनीयञ्जलं समर्पयामि। गन्धोदकस्नानम् अग्गोषुनाते अग्गोषुः विद्यानां परुः गन्धस्ते सोममवतु मदाय रसो अत्युतः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आत्मनीयञ्जलं समर्पयामि। शुद्धोदकस्नानं शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनाः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रौद्रानभोरूपाः पर्जन्याः। गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यताम्। शुद्धोदकस्नानं
समर्पयामि महाभिषेक